श्रीगुरुभ्यो नमः अथ श्रीनवदुर्गास्तोत्रं हरिद्राभं चतुर्वादो हारिद्रवसनं पाशाङ्कुशधरं दैवं मोदकं दन्तमेव वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् रुषारूढां शूलधरां शैलपुत्री यशस्विनीं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चन्दकोपास्त्रकैरुता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशा रुधिराप्लुतमेव च दधानाहस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे सिंहासनगता नित्यं पद्माशितकरद्वया, शुभादास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायिनी शुभं दद्यात् देवी दानवघातिनी एकवेणी जपाकर्णा पूरनग्नाखरासिता लम्बोष्टी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो लसल्लोह लता कण्टकभूषणा वर्धना मूर्ध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा महागौरीशुभं दद्यान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाद्यैरसुरैरमारैरपि सेव्यमाना सदा भूयात् सिद्धिका सिद्धिदायिनी इति श्रीनवदुर्गास्तोत्रं सम्पूर्णम्